श्रीदुर्गायै नमः। अष्टमोऽध्यायः। मच्छस्त्रपातसम्भूतान् रक्तबिन्दून्महासुरान् रक्तबिन्दोः प्रतिच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ती चररणे तदुत्पन्नान् महासुरान्। एवमेषक्षयं दैत्यः क्षीणरक्तो गमिष्यति। भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे। इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं। ततो सा वाजघानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापातोल्पिकामपि। तस्याः तस्य देहात्तु बहुशुश्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति। मुखे समुद्गता येष्या रक्तपातान् महासुराः।